नूतनं प्रकरणं आरभते अद्य नूतनं प्रकरणं आरभते संज्ञा प्रकरणं ह्यः समाप्तिं गता खलु पुनः आम पृच्छन्तु अद्य अस्माकं नूतनं प्रकरणं आरभते संज्ञा प्रकरणानन्तरं लघु सिद्धांत कौमुद्याम अच संधि प्रकरणम आयाति किम प्रकरणम आयाति अच संधि प्रकरणम तो अच संधि पठनात पूर्वम अच अस्माभिः ज्ञायते खलु अच इति स्वराणाम कृते एकः प्रत्याहारः स्वर वर्णानां बोधनाय कश्चन प्रत्याहारः भवति अच तद् अस्माभिः संज्ञा प्रकरणे ज्ञातम् केन सूत्रेण ज्ञातम् आदिरन्त्येन सहेता इति सूत्रेण अस्माभिः ज्ञातं यत् अच इति कश्चन प्रत्याहारः भवति यश्च स्वरवर्णानां बोधकः भवति पुनः अच संधिः संधिः इति पदं वर्तते तो सर्वप्रथमं तु अस्माभिः एतत् ज्ञेयं यत् सा नाम संधिः इति संधि किसको कहते हैं इति अस्माभिः ज्ञेयम् प्रप्रथमं पठनात् पूर्वं तो संधि जो शब्द है एषः शब्दः क्वापि पाणिनीय व्याकरणे पारिभाषिक रूपेण नोक्तः हां संधि शब्द का कहीं प्रयोग हमको प्रायः पाणिनीय व्याकरण में दिखता नहीं है तथापि अच संधि इति प्रकरणस्य नाम विद्यते तो यदा वयं किञ्चित् अन्वेषणं कुर्मः चेत् एतद् आयाति यत् संहिता संहिता उक्ता आसीत् खलु कस्य संहिता संज्ञा भवति कश्चन वदेत् संहिता संज्ञा विधायकं सूत्रं किं कृपया वदन्तु आम् परः सन्निकर्षः संहिता इति संहिता संज्ञा विधायकं सूत्रम् अस्ति तो संहिता इति यः वर्तते स एव अर्थः संधिपदस्यापि भवति संहिता संध्योः पर्यायः इति वयं वक्तुं शक्नुमः संहिता भिन्ना संधि भिन्ना इति न वक्तव्यम् अपि तु या संहिता सा एव संधि इति अवगन्तव्यम् यतो हि शास्त्रेषु तथैव व्यवहारः पुनः अस्य प्रकरणस्य संहिता प्रकरणम् इति नाम भवेत् क्या नाम होना चाहिए था इस प्रकरण का संहिता प्रकरण क्योंकि संहिता शब्द का ही पाणिनि जी ने सूत्र क्रम में उल्लेख किया है आचार्यों ने व्याख्या क्रम में उल्लेख किया है किंतु अत्र संधि प्रकरणम उक्तम तत् कथम इति चेत् किम अस्ति लोक व्यवहारे संधि संहिता इत्यनयोः शब्दयोः पर्यायः भवति क्या भवति पर्याय इत्युक्ते ये दोनों समानार्थक माने जाते हैं तो संहिता कृते संहिता इति शब्दस्य कृते संधि शब्दस्यापि प्रयोगः भवति स्म अतः संहिता प्रकरणम् इत्यस्य स्थाने संधि प्रकरणम् इति उक्तम् इति अस्माभिः समाधानं दातुं शक्यते पुनः तर्हि एतत् संधिः इत्यस्य को अर्थः इति चेत् परः सन्निकर्षः संधिः इत्यपि वयं वक्तुं शक्नुमः तो अस्य सूत्रस्य अर्थः अस्माभिः यः विचारितः आसीत् यत् वर्णानाम् अर्थात् इदं व्याकरणशास्त्रं शब्दशास्त्रं तु शब्दानाम् अत्यन्तं सामीप्यं वर्णानाम् एव अत्यन्तं सामीप्यं भवति अतः वर्णानाम् अतिशयितः अत्यधिकं सामीप्यं संहिता संज्ञं भवति तद्वद् एव वर्णानाम् अत्यन्तं सामीप्यं संधिः इति उच्यते किम् उच्यते वर्णानाम् अत्यन्तं सामीप्यं संधिः इति उच्यते तो अच संधिः इति पठनात् प्राक् अस्माभिः संधिः इत्यस्य सामान्यः परिचयः ज्ञेयः सामान्य परिचय हमको इसका जान लेना चाहिए तो संधि और संहिता ये दोनों पर्याय शब्द हैं क्या कहा हमने संधि पुनः एषा
संहिता अथवा संधि कुत्र कुत्र भवति, कुत्र कुत्र नित्यं भवति इति, भवति चेत् नित्यं भवति, मतलब है तो रहना चाहिए, दिखना चाहिए, है ना। तो कहाँ कहाँ ये संधि होती है इसके लिए एक श्लोक हमको शास्त्रों में प्राप्त होता है। किम तत् श्लोकम इति चेत् संहितैक पदे नित्या, एक पदे एतस्य भावं भावग्रहणं कुर्मः केवलं संहितैक पदे नित्या, अर्थात एक पदे संहिता नित्या। तो एक पदे संहिता नित्या ऐसे लिखा हमें, पुनः एक पदे संहिता नित्या, पुनः अस्ति नित्या धातूपसर्गयोः, अर्थात धातूपसर्गयोः, धातूपसर्गयोः यत्र कार्यं तत्र संहिता नित्या। पुनः नित्या समासे, तो समासे संहिता नित्या। पुनः अस्ति वाक्ये तु सा विवक्षाम अपेक्षते, वाक्ये विवक्षाम अपेक्षते, तो एवं एतद् आगतम् यत् एकपदे धातुपसर्ग कार्ये पुनः समासे च संहिता नित्या भवति, संधिः नित्यं भवति। पुनः वाक्ये तु सा विवक्षाम् अपेक्षते, सा संहिता वाक्ये विवक्षाम् अपेक्षते, इत्युक्ते वाक्ये वक्तुः इच्छाम् अपेक्षते। यदि वयं संहिता कर्तुम् इच्छामः चेत् कुर्मः, नेच्छामः चेत् विगृहीतं प्रयोगं कुर्मः। हाँ, वाक्य प्रयोग देखिए, ये संहिता जो है एक पद में नित्य होती है, धातु उपसर्ग के कार्य में नित्य होती है, पुनः समास में संहिता नित्य होती है, किंतु वाक्य प्रयोग में संहिता विवक्षा के अधीन होती है, मतलब वक्ता के इच्छा के अधीन होती है। वक्ता कहना चाहे तो संहिता करे और ना करना चाहे तो ना करे, ये वाक्य की स्थिति होती है। इदानीं एकैकशः वयम् अस्य उदाहरणं पश्यामः किञ्चित्। एक पदे संहिता नित्या इत्यस्य को अर्थः? एतस्य पूर्णं स्वरूपम् एवं भवति श्लोकस्य, संहितैक पदे नित्या, नित्या धातूपसर्गयोः, नित्या समासे वाक्ये तु सा विवक्षाम् अपेक्षते। एवम् अस्य क्वचित् क्वचित् एवमपि पाठः दृश्यते, संध्यैकपदे नित्या, नित्या धातूपसर्गयोः, नित्या समासे, अर्थात् संहिता इत्यस्य स्थाने संधि इति शब्दस्यापि प्रयोगः शास्त्रेषु दृश्यते, अतः अपि प्रमाणितं भवति यत् संधि संहिता इत्यनयोः शब्दयोः पर्यायेण अत्र व्याकरणशास्त्रे व्यवहारः भवति। तो एक पदे संहिता नित्या इत्यस्य को अभिप्रायः चेत्, पदसंज्ञा कस्य भवति, कश्चन वदतु, पदसंज्ञा कस्य भवति, कृपया वदन्तु। आम्, सुप्तिङन्तं, जी शोभनम्, सुप्तिङन्तं पदम् इति सूत्रेण सुबन्तस्य तिङन्तस्य च पदसंज्ञा भवति। तो पदस्य संज्ञायै खण्डद्वयम् अपेक्षितं भवति प्रायः, एकः प्रकृतिखण्डः, अपरः प्रत्ययखण्डः, प्रकृतिः प्रत्ययः। तो वयम् एवं वक्तुं शक्नुमः, यत्र प्रकृतिप्रत्यययोः कार्यं करणीयं तत्र संहिता नित्या भवति, संधिः नित्यं भवति।
प्रकृति पुनः, जहां देखिए पद बनाने के लिए सुबंत और तिङन्त को पद कहते हैं, तो सुबंत कब बनेगा जब प्रकृति से सुप प्रत्यय आएंगे, और तिङन्त कब बनेगा जब प्रकृति से तिङ प्रत्यय आएंगे। तो सामान्यतया एक पद के निर्माण के लिए दो खंडों की अपेक्षा होती है, एक प्रकृति खंड होता है और दूसरा प्रत्यय खंड होता है। पुनः इयं प्रकृतिः द्विविधा भवितुम अर्हति, प्रातिपदिक रूपा पुनः धातु रूपा। सामान्येन प्रकृतिः द्विविधा, प्रातिपदिक रूपा धातु रूपा च, और प्रत्ययः च पद निर्माणाय यः प्रत्ययः अपेक्षितः सः द्विविधः इति अस्माभिः ज्ञातः। सुप् प्रत्ययः पुनः तिङ् प्रत्ययः। तो प्रातिपदिकेभ्यः सुप् प्रत्ययः भवति, पुनः धातुभ्यः तिङ् प्रत्ययः भवति इति अस्माभिः किञ्चित् चर्चितम् आसीत्। पुनः एतत् सुप् प्रत्ययः बहुधा, एतत् कदाचित् कदाचित् धातुभ्यः अपि दृश्यते। कदा? यदा धातुभ्यः कृत् प्रत्ययः भवति तदा ततः सुप् प्रत्ययः अपि दृश्यते। पुनः कृत् तद्धितः च, एतस्य विवेचनं वयम् अनन्तरं विस्तरेण द्रक्ष्यामः, किन्तु सामान्यतया एतत् जानन्तु इदानीं, यतोहि सामान्यपरिचयः अस्ति चेत् सामान्येन अस्माभिः ज्ञेयं। बहुधा श्रवणं करिष्यामः चेत् तदानीं झटिति बुद्धौ आयास्यति। पुनः प्रकृतिः कतिधा प्रातिपदिकरूपा धातुरूपा, सामान्येन सुप् प्रत्ययः प्रातिपदिकात् तिङ् प्रत्ययश्च धातुभ्यः भवति, किन्तु यदा धातुतः कृत प्रत्ययः तद्धित प्रत्ययश्च, इत्युक्ते तद्धित प्रत्यय धातुतः नहि, अश्रुपत्यादिभ्यश्च इत्येवं प्रातिपदिकादेव तद्धित प्रत्ययः भवति। कृदन्त धातुतः कृत प्रत्ययः चेत् सुप्रत्ययः अपि भवति इति सामान्येन जानन्तु। पुनः तु पदनिर्माणाय प्रकृतिः अपेक्षिता भवति, प्रत्ययश्च अपेक्षितः भवति। तो एतस्य एकम् उदाहरणं वयं पश्यामः, एतत् धातोः उदाहरणं पूर्वं पश्यामः। तो ची धातुः अस्ति, कः धातुः अस्ति? ची धातुः अस्ति। ची धातु से पुनः अस्माभिः एतत् अच् प्रत्ययः आनीयते। कः प्रत्ययः आनीयते? अच् प्रत्यय लाते हैं। तो ची को गुण करके यहाँ च की संज्ञा हो जाती है अच में, क्योंकि ये जो प्रत्यय है ये भी उपदेश कहे जाते हैं, तो अंत्य हल वर्ण की इत संज्ञा हो जाती है, फिर अ बचता है। यहाँ गुण करके चे अ, पुनः अयादेशः चयः, किम रूपं भवति? चयः। तो यहाँ पर जो ए को जो अय आदेश हुआ है, अय हुआ इसको, ए को क्या आदेश हुआ है? अय आदेश हुआ है। तो एतत् यः अयादेशः सः किमर्थं जातः इति चेत्, एतत् एकं पदम् अस्ति। कीदृशं पदम्? एकं पदम्, यतोहि अत्र प्रकृतिः अस्ति, प्रत्ययः च वर्तते, अतः एकं पदम्। एकपदे च संहिता नित्या भवति, एकपदे संहिता नित्या भवति, अतः अत्र नित्यम् एव अयादिसन्धिः करणीया। ये संधि के उदाहरण हम अभी पढ़ेंगे, अभी सामान्यतया संहिता कहाँ कहाँ नित्य होती है ये बताने के लिए मैं थोड़ा सा सामान्य परिचय दे रही हूँ। तो एक पद में कैसे संहिता नित्य होती है ये हमें जान लेना चाहिए, है ना? जी वदन्तु। इदानीं दृश्यते। अधुना न दृश्यते। अस्तु पश्यामः।
एकपदे नित्या इत्युक्ते यत्र प्रकृति प्रत्ययोः कार्यं तत्र संहिता नित्या भवति। यथा च यः इति एकं उदाहरणं दत्तम्। अत्र ची धातु अस्ति, धातु कः चीय चयने एवं तु अस्ति, किन्तु यकारस्य इति संज्ञा भवति यतो हि धातुः उपदेशः, उपदेशे अन्तिम हलवर्णस्य इति संज्ञा भवति। अतः चीय चयने इत्यस्मात् धातोः अच प्रत्यये कृते चयः इति रूपं निष्पद्यते। चयः इति इत्यत्र ची अच इत्यनन्तरं पुनः गुण भवति इति वयं सर्वं विचारयिष्यामः। ये बुद्धाः सन्ति ते किञ्चित् अवगच्छेयुः एतदर्थम् इयं चर्चा इदानीं कृता। तो चे अ इति दशायां पुनः अयादि सन्धि अत्र अवश्यम् अवश्यं भवत्येव, यतोहि एकपदम् अस्ति, एकपदे च संहिता नित्या। तथैव जी धातु इत्यनेन जी धातुना वयं जयः इति रूपं निर्मातुं शक्नुमः। पुनः मया उक्तं धातूपसर्गयोः संहिता नित्या भवति। कुत्र नित्या भवति? धातूपसर्गयोः यत्र कार्यम्। द्वितीयखण्डः अस्माकं किं? धातूपसर्गयोः। यत्र धातूपसर्गयोः कार्यं भवति तत्र संहिता नित्या। पुनः एतस्य एकम् उदाहरणं पश्यामः। प्र इति उपसर्गः, एति इति धातोः रूपमस्ति। तो प्र इति उपसर्गः पुनः एति इत्यत्र इणगतौ धातुः। तो अत्र नित्यम् एव संहिताकार्यं भविष्यति, अर्थात् नित्यम् एव सन्धिकार्यं भविष्यति, अनयोः पृथक्तया कदापि प्रयोगः न भविष्यति। प्र इति इति वदामः चेत् अशुद्धम् एव, तथैव चे अ इति वदामः चेत् अशुद्धम् एव। तत्र अस्माभिः अवश्यम् अवश्यं सन्धिः करणीयः एव। तो प्र इति इत्यत्र वृद्धिसन्धिः भवति, तु प्रैति इति रूपं निष्पद्यते। किं रूपं निष्पद्यते? प्रैति। एवं प्रकारेण धातोपसर्गयोः यत्र कार्यं, यत्र उपसर्गेन सह धातोः योगः, तत्र नित्यैव संहिता कार्यं भवति, नित्यैव सन्धिकार्यं भवति। जहाँ पर धातु और उपसर्ग को, उपसर्ग का कार्य करना होगा, अर्थात उपसर्ग धातु से पहले उपसर्ग लगा होगा, वहाँ पे भी नित्य ही संहिता होगी, अर्थात नित्य ही हमको वहाँ संधि करनी ही पड़ेगी, उसको हम पृथक पृथक प्रयोग नहीं कर सकते हैं, वो अशुद्ध माना जाएगा। तथैव द्वितीय उदाहरण पश्यामः चेत्, प्रति इति उपसर्ग पूर्वकात् आगच्छति इति प्रयोगः अस्ति चेत् एतस्य पृथक् प्रयोगः अशुद्धं भविष्यति। तो अत्र अस्माभिः यणसन्धिः अवश्यं करणीया एव, तेन प्रत्यागच्छति, प्रत्यागच्छति इति रूपं निष्पद्यते। एवं प्रकारेण एकपदे संहिता नित्या, धातूपसर्गयोः कार्ये संहिता च नित्या। पुनः अस्माभिः किम् उक्तम्? अवगतवन्तः खलु? कश्चन प्रश्नः अस्ति इदानीं यावत्। अत्र द्वयमपि उपदेशः अस्ति, धातुः उपदेशः, प्रत्ययश्च उपदेशः। तु हलन्त्यम् इति सूत्रं किं करोति? उपदेशे अन्त्यं हलवर्णानाम् इति संज्ञां करोति। तो उपदेशे अन्त्यं हल वर्तते यकारः, पुनः उपदेशे अन्त्यं हल अस्ति चकारः। तो अनयोः इति संज्ञा हलन्त्यम् इत्यनेन भविष्यति। पुनः यस्य इति संज्ञा भवति तस्य लोपः भवति, तो अनयोः लोपः भविष्यति, एतत् लुप्तं भविष्यति इतः। तो किम् अवशिष्टं? ची आम। पुनः एकं सूत्रम् अस्ति, गुणविधायकं सूत्रम्। तो तेन गुणः भवति, कस्य? इकारस्य गुणः। तो गुण अस्माकं पार्श्वे गुणत्रयम् अस्ति, अ ए ओ। तो यस्य स्थानप्रयत्नं तु वयं साम्यं कुर्मः, किन्तु यावत् साम्यं भवति
अधिकाधिकम येन गुणेन साम्यम स एव गुणः आदेशव्यः। तो इकारेण सह एकारस्य साम्यम भवति, अतः अत्र एकारः गुणः। तो छे पुनः अकारः, पुनः एच प्रत्याहारानन्तरम् अच् भवति चेत् एचो अयवायावः इति अयादिसन्धिविधायकं सूत्रमस्ति, अग्रिमे आयास्यति इदानीं किञ्चित् कालानन्तरम्। तेन एकारस्य स्थाने किं भवति, च पुनः ए अस्ति अत्र, पुनः अ अस्ति, तो एकारस्य स्थाने भविष्यति अय हलन्तम्। पुनः एतद् योजयामः चेत् चय एवं जातं, चय पुनः अ, तो एतत् पूर्णं कुर्मः चेत् चय, पुनः इतः सुप् प्रत्ययः आगच्छति अत्र, सुप् तस्य विसर्गः भवति। कथं भवति इति वयं षड्लिङ्गे ज्ञास्यामः विविच्य। तो चयः इति रूपम् एवम् अस्माकं निष्पन्नं भवति। हा, तो एवं प्रकारेण अयं धातूपसर्गकार्यमिदम्, धातुपसर्ग नहीं, एक पद कार्यम। हाँ, ये तो एक प्रकृति प्रत्ययोः कार्यम् अस्ति एतत्। हाँ, एतद् अवगतं खलु? कृपया ज्ञापयन्तु। चे प्लस अ तथा यण् किमर्थं न भवति? अत्र यण् एतदर्थं न भवति, यतो हि किम् अस्ति, सामान्यं शास्त्रं भवति, पुनः तस्य बाधकान्यपि शास्त्राणि भवन्ति एव। हाँ, तो प्रत्ययः अस्ति खलु, तो प्रत्ययेषु अस्माभिः विचारः करणीयः भवति। एकं सूत्रम् अस्ति सार्वधातुक आर्धधातुकयोः, इत्युक्ते सार्वधातुक आर्धधातुक प्रत्ययः यदा परे भवति तदा गुणकार्यम् एव क्रियते, सार्वधातुक आर्धधातुकयोः इति सूत्रेण। अतः अत्र गुणकार्यम् एव क्रियते, न तु सामान्येन यण् सन्धिः। अवगतं खलु? जी, अन्य कश्चन प्रश्न? प्रत्यया संहिता किमर्थम् इत्यस्य कृते एकः नियमोऽपि वर्तते पाणिनीय व्याकरणशास्त्रे, यत् अपदं न प्रयुञ्जीत, अपदं न प्रयुञ्जीत, अर्थात् अपद का प्रयोग नहीं करना चाहिए, बिना पद का निर्माण किए हमको वो उन अक्षर समुदायों का प्रयोग नहीं करना चाहिए, वो अशुद्ध माना जाता है। ये पाणिनीय व्याकरण शास्त्र में नियम है, इसलिए भी हमको पद को बनाना जरूरी है, और पद को बनाने के लिए दो खंडों का मेल अपेक्षित होता है, उसमें प्रकृति खंड और प्रत्यय खंड। तो उभयोः यदा मेलनं कुर्मः चेत् संहिता कार्यम अथवा संधि कार्यम अवश्यं भवत्येव, इत्येव संहितैक पदे नित्या इत्यस्य अभिप्रायः अस्ति। जी, अवगतवन्तः? पुनः किम् आसीत्, तृतीयः अंशः अस्माकम् आसीत् नित्या समासे, संहिता कुत्र नित्या भवति, समासे। यत्र समासः भवति तत्र संहिता नित्या भवति। अत्र पश्यामः, एकं वयं सामान्येन जानीमः खलु पीताम्बरः इति शब्दं जानीमः, तो अस्य विग्रहः कः भवति, एतत् समस्तं पदं भवति अस्माकं, कीदृशं पदं भवति, समस्तं पदं। किन्तु अत्र पीतम् अम्बरं यस्य इति विग्रहे कृते सति, पुनः समासे ये यानि कार्याणि भवन्ति विभक्तिलुक इत्यादीनि, तान् कृत्वा पीत पुनः अम्बर, अम्बर पुनः एतेन समुदायेन पुनः सुप् प्रत्ययः आगच्छति, यद्यपि पदनिर्माणाय, किन्तु एतत् समासः अस्ति, अयं समासः। तो पीतम् अम्बरम् इत्युक्ते, पीतम् अम्बरम् इति वदामः चेत् हरिः इत्यर्थः नागन्तुम् अर्हति, अतः तदर्थं किं समासे नित्या संहिता करणीया। तो अत्र संहिता नित्या भविष्यति चेत् अकारानन्तरं त इत्यत्र किम् अस्ति, एतत् त, पुनः अ इति एवं वर्तते खलु, तो अकारानन्तरम् अकारः चेत् दीर्घः आदेशः भवति, तो पीताम्बरः इत्येवं
संधिकृतं संहिताकृतं पदम एव अन्य पदार्थं बोधयितुं क्षमः समासार्थं बोधयितुं क्षमः। अतः समासेषु यत्र कुत्रापि वयं पदद्वयोः समासं कुर्मः सम्मसनं कुर्मः इत्यपि वयं यद्यपि समासप्रकरणे सम्यक् पठिष्यामः को नाम समासः पुनः कथं कथं तस्य प्रक्रिया इति, किन्तु अत्र सामान्येन संहिता नित्या भवति इति दर्शयितुं पीताम्बरः इति उदाहरणं दर्शयामि। तो अत्र पीतम् अम्बरं यस्य इति बहुव्रीहि समासः, पुनः पदद्वयम् अस्ति पीत अम्बर इति, तो अनयोः मध्ये नित्या एव संहिता भविष्यति, अत्र वैकल्पिकी न भवितुम् अर्हति। तो एक पदे पुण्य पुनः धातूपसर्गयोः यत्र कार्यं तत्र पुनः समासे संहिता नित्या भवति एतेषु त्रिषु स्थलेषु। पुनः का खण्डः आसीत्, वाक्ये तु सा विवक्षाम् अपेक्षते, वाक्ये समान संहिता विवक्षाम् अपेक्षते। तो एकं वाक्यं पश्यामः वयं, न अहम् इत्युक्ते न अहम् वेद्मि, अहम् न जानामि इत्यर्थः तस्य, न अहम् जानामि इति वाक्यम् अस्ति। तो एतस्यापि प्रयोगं कर्तुं शक्नुमः, पुनः न अहम् इत्यनयोः सन्धि कृत्वापि प्रयोगं कर्तुं शक्नुमः, नाहं जानामि, न अहम् जानामि इत्यपि प्रयोगः शुद्धम्, पुनः नाहं जानामि इत्यपि प्रयोगः शुद्धम्। यतो हि वाक्ये वाक्यनिर्माणक्रमे संहिता वक्तुः इत्युक्ते यः वदति तस्य विवक्षाधीना, तस्य इच्छाधीना भवति का संहिता। अर्थात वाक्य जब हम बोलते हैं तो वाक्य में संधि होगी या नहीं होगी इसका नियमन कौन करता है? इसका नियमन वक्ता ही करता है। किंतु यतो हि नियमः दर्शितः, नियम जो दिया है हमारे पास उसमें ये कहा है कि वाक्य तु वाक्य में वो संहिता विवक्षा की अपेक्षा रखता है। अर्थात वाक्य में संहिता वक्ता के इच्छा के अधीन है, वो चाहे तो संधि करके संयुक्त पदों का प्रयोग करे और वो चाहे तो पृथक पृथक करके सरल अर्थ को ज्ञापन करते हुए शब्दों का प्रयोग करे। वाक्य में संहिता वक्ता के इच्छा के अधीन है। एवं प्रकारेण अस्माभिः एतद् ज्ञातम् यत् एक पदे धातूपसर्गयोः कार्ये पुनः समासे च संहिता नित्या, वाक्ये च वक्तुः इच्छाधीना संहिता भवति, संधिः एव च संहिता। अस्तु, एतद् अस्माभिः ज्ञातम्। पुनः अस्माभिः एतत् संधिः कतिविधः सामान्येन इति वयं पश्यामः। एतत् पञ्चसन्धि इति सामान्येन प्रयोगः क्रियते खलु, अस्माभिः सर्वैरपि प्रायः श्रुतं स्यात् पञ्चसन्धिप्रकरणम्, पञ्चसन्धि षड् लिङ्ग ये सब हमने सुन रखा है। तो ये पञ्चसन्धि कैसे कहा गया ये इसका हम विचार करते हैं यहाँ पर। तो संधि के पांच भेद प्रायः कहते हैं। तो कति भेदाः अस्य, पञ्च भेदाः भवन्ति। पूर्वं स्वरसन्धिः, स्वरसन्धिः एव अच् सन्धिः इत्युच्यते। यत् प्रकरणम् अस्माकम् अस्ति खलु तदस्ति अच् सन्धिप्रकरणम्। तो एकः भेदः अयं सन्धिः अच् सन्धिः इति। पुनः व्यञ्जनसन्धिः, व्यञ्जनसन्धिः अथवा यमेव सन्धिः किमुच्यते हलसन्धिः इत्यपि उच्यते। पुनः तृतीयः भेदः विसर्गसन्धिः, विसर्गसन्धिः भवति। पुनः चतुर्थः भेदः प्रकृतिभावः, पुनः पञ्चमः भेदः भवति स्वादिसन्धि, स्वादिसन्धि। यद्यपि वयं तत्तत् स्थलेषु एतत् सम्यक् विचारयिष्यामः तथापि इदानीं सामान्येन पञ्चसन्धिः इति प्रयोगः कथम् इति विचारितम्।
स्वर संधि एकम पुनः अच संधि हल संधि विसर्ग संधि पुनः प्रकृति भाव संधि स्वाद संधि च अत्र केचन तु एवं पृथक पृथक कृत्वा संधेह पंच भेदाः आमनन्ति किन्तु यदि वयं पुनः एतत् किञ्चित् विविच्य पश्यामः चेत् प्रकृति भावः अच संधौ अन्तर्भवति। प्रकृति भाव किसमें अंतर्भूत होता है? अच संधि का ही एक भेद है प्रकृति भाव। तो अच संधि का ही कुछ लोग भेद मानते हैं, और ये स्वादि संधि जो है ये विसर्ग संधि का भेद है ये कहते हैं। यथा एतत् पुनः एवं प्रकारेण बहुत्र एतदेव लिखितम्। एतत् भेदत्रयम् एव बहुत्र प्रतिपादितम् अस्ति, किन्तु पंच संधि इति व्यवहारः कथम् इति चेत् एते संधि भेदान अंगीकृत्य एव पंच संधि इति व्यवहारः क्रियते। तो सर्वप्रथमं अस्माकं किं प्रकरणम् अस्ति चेत् अच संधि प्रकरणम् अस्ति। अच संधि प्रकरणम् अस्ति। किं प्रकरणम् अस्ति? अच संधि प्रकरणम्। अच संधि प्रकरणे पुनः अस्य नाम अच संधि प्रकरणं किमर्थं कृतं? यतो हि अत्र किं भवति, अचाम एव संधि कार्यं प्रायः दर्शितं भवति। ऐसा नहीं है कि सभी अचों का कार्य यहाँ पर दिखा दिया गया है, किंतु बाहुल्येन ये जो प्रकरण बताया गया है यहाँ पे बाहुल्येन अचों की जहाँ जहाँ पर संहिता है उस कार्य को दिखा दिया गया है। पुनः एक विषय मया इतोपि वक्तव्य कि ये जो संधि प्रकरण जो बनाया है आचार्य ने, संधि प्रकरणम यत् कृतम् अस्ति तत् किमर्थम्? यद्यपि संहिता नित्या तत्र इति उक्तम्, किंतु नित्यायाम संहितायाम सत्याम कीदृशः आदेशः कुत्र भवतु इति नियमयितुं संधि प्रकरणस्य आरम्भः। हमारे मन में संशय उत्पन्न हो सकता है ना कि एक पद में संहिता नित्य हो गई, धातु उपसर्ग में नित्य है, समास में नित्य संहिता है, तो जब नित्य है वहां होना ही होना है, तो फिर इस प्रकरण का विवेचन यहाँ क्यों कर रहे हैं? तो कहते हैं ये जो व्याकरण शास्त्र है ये नियामक शास्त्र है, शुद्ध और अशुद्ध प्रयोग का नियमन करता है कि हमको शुद्ध का ज्ञान होना चाहिए, कहाँ कैसा प्रयोग करने पर शुद्ध रूप माना जाता है। एतस्य नियमनं कर्तुं, इसका नियमन करने के लिए ये संधि प्रकरण का आरंभ करते हैं, है ना। तो सर्वप्रथमं अच संधि प्रकरणम् अस्ति अस्माकम्। अच संधि प्रकरणेपि अच संधेः प्रायः सप्तभेदाः भवन्ति इति वयं वक्तुं शक्नुमः। अच संधि के कितने भेद कर सकते हैं हम? सात भेद कर सकते हैं। प्रथमं एतत् अच संधिं पठामः किञ्चित्। अच संधिः अच संधेः सप्त भेदाः। यण संधिः पुनः अयादि संधिः अस्य सप्त भेदाः। गुण संधिः वृद्धि संधिः पूर्व रूप संधि, पर रूप संधि, पुनः दीर्घः। सामान्य भेद एक दीर्घः विशिष्टः, दीर्घः त्रयः कुर्मः दीर्घ संधि अथवा पृथक्तया लिखामः दीर्घ संधि। एवं कृत्वा अच संधेः अच संधेः सप्त भेदाः वयं वक्तुं शक्नुमः। यत् आयास्यति इदानीं प्रकरणे यत्र यत्र यः भेदः आयास्यति तस्य उल्लेखः कृत्वा मया दर्शयिष्यते। अत्र सामान्येन इदानीं जानन्तु यत् अच संधेः सप्त भेदान् वयं विभाज सप्त भेदान् कर्तुं शक्नुमः।
यण संधि ही पुनः अयादि संधि ही गुण संधि ही विधि संधि ही पूर्व रूप संधि ही पर रूप संधि दीर्घ संधिश्च। तत्र सर्वप्रथमं अच संधि प्रकरणे यण संधेः उल्लेखः अस्ति। कस्य उल्लेखः अस्ति? यण संधेः उल्लेखः अस्ति। यण संधि इत्युक्ते यण आदेश रूपेण प्रायः प्रयुज्यते। तो अस्माकं अच संधि प्रकरणस्य प्रथमं सूत्रं भवति इको यणचि। किं सूत्रम् अस्ति? इको यणचि। एतत् पश्यामः। अस्माकं एतत् इको यणचि। आम्, एतत् सूत्र विचारात् पूर्वम् अहम् एकं विषयम् इतोपि वक्तुम् इच्छामि यत् सन्धिप्रकरणे प्रायः अंशत्रयं विचारणीयम्। अस्माभिः सर्वैः अपि स्पष्टावगमाय अंशत्रयं विचारणीयम्। हमको तीन चीजों का विचार अवश्य कर लेना चाहिए संधि प्रकरण में। किंता एक स्थानी पुनः आदेश पुनः तीसरा निमित्त। हमको तीन बातों का विचार संधि में अवश्य अवश्य करना चाहिए। केच त्रयः अंशाः इति चेत् स्थानी कः, ये विचार हमको करना चाहिए। आदेशः कः, एषः विचारः अस्माभिः करणीयः। पुनः निमित्तं किम् इति अस्माभिः विचारणीयः। अब हमको ये जानना है कि स्थानी क्या होता है, आदेश क्या होता है और निमित्त क्या होता है। स्थानी उसको कहते हैं जिसके स्थान पर कोई आदेश होता है। यस्य स्थाने अन्यः विधीयते, हाँ, जिसके स्थान पर अन्य कुछ विधान किया जाता है उसको स्थानी कहते हैं। स्थानी वो होता है जिसके स्थान पर हमको आदेश करना है, जिसको आदेश करना है या फिर जिसके जगह पे हमको आदेश करना है उसको क्या कहते हैं? स्थानी। पुनः द्वितीय अंश का विचार योग्य है इति चेत् आदेशः, कि आदेश क्या हो रहा है, उस स्थानी के स्थान पर हमको क्या आदेश करना है, कौन सी चीज रख देनी है, है ना। आदेशः, आदेशः इत्युक्ते येन विधीयमानेन अन्यः निवर्तते स आदेशः, जिसके विधान कर, विधीयमान और अविधीयमान हमने पढ़ा है ना सामान्यतया, तो वहां हमने ये देखा था, हमने इधर के अंश को, ये जैसे यण आदेश होता है तो हमने दो खंड ही किया था उसका, स्थानी और आदेश, क्योंकि अवगम में हमको अवबुद्ध अवबोध के लिए सारल्य हो इसलिए मैंने इसके दो खंड दिखाए थे, स्थानी और आदेश। पर स्थानी का जो खंड था इसमें दो चीजें प्रायः होती हैं, स्थानी होता है और निमित्त होता है। अर्थात एक तो वो होता है जिसके स्थान पर हमको आदेश करना हो और दूसरा वो होता है जिसके रहने पर हमको आदेश करना हो, अर्थात कारण। आदेश के प्रति जो कारण होता है उसी को निमित्त कहते हैं। इदानीम् अत्र उदाहरणं पश्यामः, अनेन सुस्पष्टं भविष्यति अस्माकं इको यणचि। अत्र एषा स्थिति भवति, इक भवति, पुनः अच भवति, हाँ? तो यण इति आदेशः, हाँ, यण इति आदेशः। अत्र यहाँ आदेश क्या है? यण है। ये यण किसके स्थान पर होता है? तो इक के स्थान पर होता है। अतः इक जो है ये स्थानी हो जाता है। क्या होता है? स्थानी। पुनः यण इति किम्? यण इति आदेशः, आदेशः। पर ये जो स्थिति बनाई है कि इक के बाद अच रहे तभी इक के स्थान पर यण होगा, ये जो अच परे रहे, ये जो अच को निमित्त मान रहा है, अच को कारण मान रहा है,
कि यहाँ अच अगर नहीं होगा और यहाँ अगर हल होता है तो इकस्थाने तदानीं यणा देशः न भविष्यति। तो ये जो कारण बन रहा है यहाँ अच, इसी को हम निमित्त पद से कहते हैं। किस पद से कहते हैं? निमित्त पद से कहते हैं। सामान्य ना ये स्थानी, ये आदेश और ये निमित्त एवं वयम अवगंतुम शक्नुमः। हाँ, पुनः अस्य विविच्य पश्यामः इदानीम् अर्थः कथम् भवति इति।